नान्त्वा प्रियपति गुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वशो ममाहमजानि गर्भधमा त्वमजासि गर्भधमा गायत्री त्रिशुभगत्यानुष्टपञ्चाशः बृहत् श्रीहाकुप्सूचिभिः सम्यन्तु त्वाधिपदा जा शकटपदा त्रिपदा जा शकटपदा विचन्दा जा चचन्दाः सूचिभिः सम्यन्तु त्वा सहसोमाः सह छन्दसावृतः सह प्रमारिकयः सप्तदिव्याः पूर्वीकां पन्थामनुदृश्यधीरा अन्वालेभिरत्यो नरस्मिन् जाग्रतो दूरमुदयति दैवं तदुसप्तस्य तथैवेति दूरङ्गमं ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु जीर्ण कर्माण्यपसो मणि किलो जगेन कृणवन्त विदधे कुधीराः शतपूर्वं यचमन्तः प्रजानातन्मे मेनः शिवसङ्कल्पमस्तु जगज्ञानमुतचेतो धृतिश्च ज्योतिरन्तरमृतं प्रजासु तस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु जेनेदं भूतं भुवनं भविष्यत् परिगृहीतमृतेन सर्वं जेन यज्ञसायते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन्नुचः सामजो ग्वंकी यस्मिन् प्रतिष्ठिता रथनां भाविवाराः यस्मिन् चित्तगुं सर्वमोतं प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुकारतिरस्वानिव जन्मनुज्ञानेनीयतेभिर्विवाजिनैव अतिप्रतिष्ठन् जदजरञ्जरिष्ठन् तन्मे मनः शिवसङ्कल्पमस्तु हरि ॐ सहस्रशीर्षः पूर्वः सहस्रजः सहस्रपादः सभोमृगुं सर्वतदृष्टात् चतुर्शतसङ्कुलं पूर्वकैवेदगुं सर्वं जन्मोतं च भाव्यं उतावृतत्वशेषानो जदन्नेनातिरोहति एतावानश्च महिमातो जायाश्च पूरुकः पादोश विश्वाभूतानि त्रिपादशावृतं दिवि त्रिपादोदौदयपूरुकः पादोषेहा भवद्पुनः ततो विक्रम ग्रामशासनानसने अभि ततो विराट जायत विराजो अधिपूरुकः सजातो अत्यधिकतशात् भूमिमतो पुरः तस्मात् जज्ञात् सर्वभूतः संभितं जगदाजम् वशोस्ताचक्रेवायव्यानारण्याग्राव्याजते तस्मात् जज्ञात् सर्वभूतरिचः सामानि जज्ञिरे छन्दा गुंसि जज्ञिरे तस्मात् जायत तस्मात् स्वा अजायन्त कीचो भयादतः गावो जज्ञिरे तस्मात् जाता अजावयः तं जनं बहिर्दित प्रोचन् भुर्गं जातमग्रतः तेन देवा जयन्त साध्यादिकयचते यत्पुरुखं भरदो कथिताभ्यकल्पयन्नामुखं किमस्यासि किं बाहो किमोरो बाधा उचेते ब्राह्मणस्य मुखमासि बाहो राजन्यः कृतः ऊरो तदश्यदेशः परिभ्यां गुंशूत्रौ अजायत चन्द्रमा मनसो जातदक्षोः सूर्यो अजायतः श्रोत्राद्वायस्य प्राणस्य मुखादग्निरजायत नाभ्याः शीतन्तरिक्षगुंसिष्णोद्रोः समवर्तता परिभ्यां भूमिदृशः श्रोत्रादधा लोकान् न कल्पयन्नादपुरुषेणाभिका देवादज्ञमतन्वतो वसन्तो शासीदात्मा ग्रीष्मैदमः शरद्दविः सप्ताशासन् भरितस्त्रिः सप्तसमितः घृताः देवादजतन्वाना अवदनन् पूर्वकं वसो माजगेन जगमयजन्त देवासानि धर्माणि प्रथमान्यः सन्नादेहनाकं महिमानः चन्द्रयद्रवोर्वे साध्याः सन्ति देवाद्भ्यः संवृताः जतवीरसा च विश्वकर्मणः समवर्तताग्रे तस्य तुष्टाभिद्रूपमेति तन्मृतस्य देवत्तमा जात
जनमग्रे वेदामेतां पुरुषं महान्तमादित्यवर्णं तपसा परसार्धातमेव विदित्वा निमित्तुनान्यः पन्था विदति यनाय प्रजापति सरति गर्भे अन्तर्जायमानो बहुधा विजायते दश ज्योतिं परिवसन्ति धीरा तस्मिन् हतस्रभुवनानि विश्वा ज्योतिर्विभ्यातपति ज्योतिवानां पुरोहितः पूर्वो ज्योतिर्भ्यो जातो नमो रुचाय ब्रह्महि रुचं ब्राह्मं जनयन्तो देवा ब्रुवन् यस्यैवं ब्राह्मणो विद्यात् सेवा शन्वसि श्रीशते लक्ष्मी शब्न्या बहोरात्रि पार्श्वे नक्षत्राणि रूपमश्विनो व्याप्तम् अश्नन्निकाणो मयि गाणं सर्वलोकं मयि गाण हरिः ओम्।